हरिः ॐ श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् यो जाता ओषधयः देवेभ्यस्त्रियुगम् त्रियुगम् पुरा त्रियुगम् पुरेति पुरा बभ्रूणामहम् अहगुं शतम् शतन्धामानि धामानि सप्त च धामानि धामानि सहस्रम् सहस्रमुदवः इति रुहः शतक्रत्वः शतक्रत्वो यूयम् शतक्रत्व इति शतक्रत्वः यूयमिमम् इमम् मे अगतम् अगतम् कृतेति कृता पुष्पावती प्रसूवती पुष्पावतीरिति पुष्पवती प्रसूवती फलिनी प्रसूवतीरिति प्रसूवती फलिनीरफला फला उत उदेत्युत अश्वादिव सचित्वरीः त्वरीर्विरुधः सचित्वरीरिति सचित्वरीः विरुधः पारयिष्णवः पारयिष्णव इति पारयिष्णवः ओषधीरिति मातरः मातरस्तत् तद्वः ओ देवी देवीरूप ब्रुवे इति ब्रुवे पागुंसि विघ्नतेः घ्नतिरिति विघ्नतेः तरपः चातयमानाः चातयमाना इति चातयमानाः श्रद्धेवः निषदनम् निषदनम् पर्णे निषदनमिति निषदनम् पर्णेवः वसतिः वसतिः कृता कृतेति कृता गोभाजयिते गोभाजयिति गोभाजः किल सथयत् सनवथ नवथ पूरुषम् पूरुषमिति पूरुषम् यदहम् अहम् वाचयन् वाचयन्निमाः ओषधीः ओषधीर्हस्ते हस्त आदधे आदध इत्यादधे आत्मा यक्ष्मस्य यक्ष्मस्य नश्यति नश्यति पुरा पुराजीव गृभः जीवगृभो यथा जीवगृभ इति जीवगृभः यथेति यथा ओषधयः ओषधयः सङ्गच्छन्ते सङ्गच्छन्ते राजानः सङ्गच्छन्त इति सङ्गच्छन्ते राजानः समितौ समिताविव समिताविधि संवितौ विवेतीव प्रस्तः उच्यते उच्यते भिषगे रक्षोहामीव चातनः रक्षोहेति रक्षः हामीव चातन इत्यमीव चातनः कृतिः कृतिः नामवः माता माता यूयम् यूयग्स्थ संकृतेः संकृतिरिति संकृतिः शराः पदत्रिणीः स्तनयति आमयति निष्कृतेति कृता अन्यावः अन्यामवतु त्वन्यान्यस्य उपवतेत्यवत सर्वाः ओषधयः संविधाना इदं संविधाना
इति संविदानाः मे प्रवचः च इति वचः सुष्मा ओषधीनां गावः गोष्ठादिति गोष्ठाद् ीरते फलगुं सनिष्यन्ति नामात्मानं तव पुरुषेति पुरुषाः विश्वाः परिष्ठास्तेन परिष्ठा इति परिस्थाः तेनैव व्रजमक्रमुः क्रमुरित्यक्रमुः ओषधयः प्राचुच्यमुः अचुच्यवर्यते किञ्च अनुवागोरपः यास्ते आतस्थुरात्मानम् आतस्थुरित्यास्तुः आत्मानय्या विविशुः परुः विविशुरित्याविविशुः परुरिति परुः आस्ते यक्ष्मं वीर्वाधन्तामुग्रः मध्यमशीरिव मध्यमशीरिति मध्यमशीरिवेतीव यक्ष्म प्रपतश्येनेन गिगिदेविना साकं वातस्य ध्राज्या साकन्नस्य निहाकयेति निहाकया स्वावतीगुं सोमवतीमित्यश्ववती सोमवती मूर्जयन्ति सोमवतीमिति सोमवती मूर्जयन्ति मुदोजसमित्युत् ओजसम् आवित्से सर्वाः ओषधीरस्मै अरिष्टतातय इत्यरिष्टतातये फलाः पुष्पायाश्च पुष्पिणी बृहस्पति प्रसूताः मुञ्चन्तु गुंहसः इत्यगुंहसः ओषधयः सोमराज्ञी प्रविष्टाः सोमराज्ञीरिति सोमराज्ञी पृथिवी प्रविष्टानिति प्रविष्टाः मनोन्वित्यनो सान्त्वमसि तमेत्युदमाप्रणः जीवातवे सुवेति पतन्तिरित्यवदन्तिवः ओषधयः परि जीवमश्नवामहैन सरिष्याति पुरुष इति पुरुषः उपशृण्वन्ति शृण्वन्तीत्युपशृण्वन्ति याश्च दूरं परागता इति परागताः सङ्गत्येति सङ्गत्य सर्वा अस्मै
अस्मै सन्दत्त भेषजमिति भेषजम् आवह गोरिषते षट्खनिता यस्मै अहं खनामि वः इति वः चतुष्पद चतुष्पदस्माकम् चतुष्पदिति चतुः अस्माकं सर्वमस्तु अस्त्वनातुरम् अनातुरमित्यनातुरम् ओषधयः संवदन्ते सोमेन सह राज्ञा गिराज्ञा यस्मै करोति ब्राह्मणस्तनो राजन् पारयामसीति पारयामसि मानः हि गुंसीते जनितायः पृथिव्याः आदिवम् सत्यधर्मा जजान सत्यधर्मेति सत्यधर्मा जजानेति जजान चन्द्रा बृहते जजान कस्मै देवाय हविषा विधेमेति विधेम अभ्यावर्तस्वेत्यभिआवर्तस्व यज्ञेन पयसा सहेति सह अग्निरिषितः ऋषितो वा सर्पत्विति सर्पतो शुक्रं यत् चन्द्रं यत् भूतं यत् यज्ञियमिति यज्ञियम् देवेभ्यो भरामसीति ऊर्जमहमितः आददे तस्य धाम्नः अमृतस्य योनेरिति आनः कोषु विशतो औषधीषु जहामि श्रवो वयः महिभ्राजन्ते अर्चया विभावसो इति विभावसो बृहद्भानो शवसा इति बृहद्भानो श्रवसा वाजमुख्यम् दधासि दाशुषे कवे रज्यन्नग्ने प्रथयस्व जन्तुभिरिति जन्तुभिः अस्मे रायः इत्यस्मे रायो अमर्त्येत्यमर्त्य शतस्य वपुषः विराजसि पृणक्षि सानसिं रयिमिति रयिम् ऊर्जो नपाज्जातवेदः सुषस्तिभिः जातवेद इति जातवेदः सुषस्तिभिर्मन्दस्व सुषस्तिभिरिति सुषस्तिभिः मन्दस्वधीतिभिः हितः हित इति हितः इषः इति त्वे सन्दधुः भूरिरेतसः
भूरिरेतसश्चित्रोतयः भूरिरेतस इति भूरिरेतसः चित्रोतयो वामजाताः चित्रोतय इति चित्रभूतयः वामजाता इति वामजाताः पावकवर्चाः शुक्रवर्चाः पावकवर्चा इति पावकवर्चाः शुक्रवर्चा अनूनवर्चाः शुक्रवर्चा इति शुक्रवर्चाः अनूनवर्चा उत अनूनवर्चा इत्यनूनवर्चाः उदियर्षि यर्षि भानुना भानुनेति भानुनाः पुत्रः पितरा तरा विचरन् विचरन्नुपचरन्निति विचरन् उपावसि उभे उभे प्रणक्षि उभेत्युभे प्रणक्षि रोदसी रोदसी इति रोदसी ऋतावानम् महिषम् ऋतावानमित्रितवानम् महिषम् विश्वदर्शनिम् विश्वचर्षणिमग्निम् विश्वदर्शनिमिति विश्वदर्शनिम् अग्निगुं सुम्नाय सुम्नाय दधिरे दधिरे पुरः रोदनाः जना इति जनाः कर्णगुं सप्रथस्तमम् शुकर्णमिति श्रुते कर्णम् सप्रथस्तमम् त्वा प्रथस्तममिति सप्रथः तमम् गिरा दैव्यम् दैव्यम् मानुषा मानुषा युगा युगेति युगा कर्तारमध्वरस्य कर्तारमिति निः कर्तारम् अध्वरस्य प्रचेतसम् प्रचेतसङ्क्षयन्तम् प्रचेतसमिति प्रचेतसम् क्षयन्तको राधसे राधसे महे मह इति महे रातिम् भृगोणामुषिजम् मुषिजम् कविक्रतुम् अविक्रतुम् प्रणक्षे कविक्रतुमिति कविक्रतुम् प्रणक्षे सानसिम् सानसि गौरयम् रयमिति रयम् चितस्थ परिचितः चित ऊर्ध्वचितः परिचित इति परिचितः ऊर्ध्वचितः श्रयध्वम् ऊर्ध्वचित इत्योर्ध्वचितः श्रयध्वन्तया या देवतया देवतयाङ्गिरस्वत् गिरस्वध्रुवाः सीदत सीदतेति सीदता आप्यायस्व जायस्व समेतु हेतु ते विश्वतः विश्वतः सोम वृष्णियम् वृष्णियमिति वृष्णियम् भवावाजस्य राजस्य सङ्गथे गथ इति सङ्गथे सन्ते पयागुंसि पयागुंसि समूयन्तो वाचाः संवृष्णियानि वृष्णियान्यभिमातिशाः अभिमातिशाः इत्यभिमाति साहः आप्यायमानो अमृताय आप्यायमान इत्याप्यायमानः अमृताय सोम सोमदिवि विश्रवागुंसि श्रवागस्युत्तमानि तमानि धिष्व तमानीत्युत्तमानि विश्वेति धिष्व ह्यस्थात् विश्वाः विश्वाः पृतनाः पृतना अरातिः अरातीस्तत् अग्निराः तद् तदु सोमः सोम आह आहेत्याः बृहस्पतिः सविता सविता तत् तन्मे आह पूषा उषामाधात् सुकृतस्य तस्य लोके कृतस्येति सुकृतस्य लोक इति लोके क्रन्दः क्रन्दः प्रथमम् समञ्जायमानः जायमान उद्यन् उद्यन् समुद्रात् उद्यन्नित्युद्यन्
समुद्रादुत पुरेशाद् पुरेशादिति पुरेशात् श्येनस्य हरिणस्य बाहु उपस्तुतम् बाहु इति बाहु उपस्तुतम् जनिम उपस्तुतमित्युपस्तुतम् जनिम तत् ते अर्वन् अवाम् पृष्ठमसि योनिः योनिरग्नेः समुद्रमभितः पिन्वमानमिति पिन्वमानम् वर्धमानम् महः पुष्करम् दिवः दिवो मात्रया वरिणा प्रथस्व प्रथस्वेति प्रथस्व ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद् विषेमतः सुरुचः रुचो वेनः सुरुच इति सुरुचः वेन आवः वरित्यावः बुद्ध्या उपमाः उपमास्य इत्युपमाः अस्य विष्ठाः सतः इति विष्ठाः सतश्च योनिमसतः असतश्च विवः इति विवः हिरण्यगर्भः सम् हिरण्यगर्भ इति हिरण्यगर्भः वर्तताग्रे अग्रे भूतस्य जातः पतिः पतिरेकः एक आसीदित्यासीत् आधार पृथिवी पृथिवीन्द्यामुत माम् कस्मै देवाय हविषा विधेम विधेमेति विधेम सप्त स्कन्द पृथिवी मनो अनुद्यामिमम् इमम् च योनिमनो अनुयः यश्च पूर्वः पूर्व इति पूर्वः योनिमनो सञ्चरन्तम् द्रप्सम् सञ्चरन्तमिति संचरन्तम् द्रप्सम् जुहोमि जुहोम्यनो होत्राः होत्रा इति होत्राः अस्तु सर्पेभ्यः ये के च पृथिवी मनो अन्वित्यनो अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः इति नमः रोचने दिवः सूर्यस्य रश्मिष्विति रश्मिषु येषामप्सु सदः अप्सित्यपसु सदः कृतम् तेभ्यः सर्पेभ्यो नमः इति नमः ईशवः यातु धानानाये धानानामिति यातु धानानाम् वनस्पति गौरणो अन्वित्यनो वटेषु शेरते तेभ्यः सर्पेभ्यः नमः इति नमः करुणास्कृता विश्वकर्मणा सुकृता विश्वकर्मणेति विश्व
कर्मण सुकृतेति सुकृता त्वा समुद्रः समुद्रवुत् उद्वधीत् सुपर्णः सुपर्णो व्यधमाना सुपर्ण इति सुपर्णः व्यधमाना पृथिवीन्द्रगुंह गुंहेति दुर्गुंह प्रजापतिः साधयतु साधयतु पृथिव्याः पृष्ठे व्यतस्वतीं प्रथस्वतीं प्रथः रथोऽसि असि पृथिवी पृथिव्यसि असि भूः भूरसि असि भूमिः भूमिरसि अस्य दितिः अदितिरसि असि विश्वधायाः विश्वस्य विश्वधाया इति विश्वधायाः विश्वस्य भुवनस्य भुवनस्य धर्त्री धर्त्री पृथिवी पृथिवीं गच्छ पृथिवी पृथिवीन्द्रगुंह पृथिवी पृथिवीं माहि गुंसीः विश्वस्मै विश्वस्मै प्राणाय प्राणाय पानाय प्राणायेति प्राणाय पानाय व्यानाय प्राणायेत्यप अनाय दानाय दानाय दानायेति वि अनाय दानाय प्रतिष्ठायै दानायेत्युत् अनाय प्रतिष्ठायै चरित्राय इति प्रतिष्ठायै चरित्रायाग्निः अभिपातु पातु मह्या स्वस्त्या छर्दिशा शन्तमेन शन्तमेन तया शन्तमेन दिशं तमेन तया देवतया देवतयाङ्गिरस्वत् गिरस्वध्रुवा सीद सीदेति सीदा काण्डात् प्ररोहन्ति काण्डात् काण्डादिति काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः रोहन्तीति प्रारोहन्ति परुषः परुषः परि परुषः परुष इति परुषः परुषः परीति परि देवानः दूर्वे दूर्वे तनु सहस्रेण सहस्रेण शतेन शतेन च चेति च शतेन शतेन प्रतनोषि तनोषि सहस्रेण तनोषीति प्रतनोषि सहस्रेण विरोहसि विरोहसीति विरोहसि तस्यास्ते देवी देवीष्टके के विधेम विधेम हविषा हविषा वयमिति वयम् अषाढासि असि सहमाना सहमाना सहस्व सहस्वारातिः सहस्व सहस्वाराति यतः यतः सहस्व सहस्ववृतनाः सहस्व सहस्ववृतन्यतः यत इति वृतन्यतः सहस्रवीर्यासि सहस्रवीर्येति सहस्रवीर्याः जिन्वा जिन्वेति जिन्वा मधुमातायते आयते मधु यत इत्युदयते मधुक्षरन्ते क्षरन्ति सिन्धवः सिन्धव इति सिन्धवः ध्वीर्मः सन्तो औषधीरित्यौषधीः मधुनक्तम् नक्तमुत उतोषसि उषसि मधुमते मत्पार्थिवम् मधुमदिति मधुमते पार्थिवगोरजः इति रजः हृद्यौरस्तु नः पिता इति पिता मधुमान्नः मधुमानिति मधुमाने वनस्पतिः वनस्पतिर्मधुमाने मधुमागुम् अस्तु मधुमानिति मधुमाने अस्तु सूर्यः सूर्य इति सूर्यः दीर्घावः गावो भवन्तु भवन्तु नः इति नः महेद्योः द्यौः पृथिवी
पृथिवी च इमं यज्ञं यज्ञं मिमिक्षता क्षतामिति मिमिक्षता कृतान्नः भरेमभिः भरेमभिरिति भरेमभिः तद्विष्णोः परमं पदं वदतुं सदा पश्यन्ति सूरयः सूरय इति सूरयः दिवीव चक्षुः आततमित्याततम् ध्रुवासि पृथिवी सहस्वभृतन्यतः स्वपृतन्यतः इति पृतन्यतः सूता देवेभिः देवेभिरमृतेन आगाः इत्यगास्ते अग्ने सूर्ये रुचः रुचमुद्यतः यतो दिवम् उद्यत इत्युत यतः आतन्वन्ति रश्मिभिः तन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वाभिः सर्वाभिरुचे जनाय नः गृधीति गृधे यावः ओ देवाः सूर्ये रुचः गोषु श्वेषु याः रुचः इति रुचः प्राग्नीताभिः अग्नि इतीन्द्र अग्नि ताभिः सर्वाभिः सर्वाभिरुचम् रुचन्नः बृहस्पते बृहस्पत इति बृहस्पते विराट् ज्योतिः इति विराट् ज्योतिरधारयत् धारयत् सम्राट् सम्राट् ज्योतिः सम्राट् इति सम्राट् ज्योतिरधारयत् धारयत् स्वराट् स्वराट् ज्योतिः स्वराट् इति स्वराट् ज्योतिरधारयत् धारयदित्यधारयत् अग्ने युक्ष्व स्वाहि ये तव तवाश्वासः श्वासो देव देवसाधवः साधव इति साधवः हरं वहन्ति वहन्त्याशवः आशव इत्याशवः स्वाहि देवहूतमाने बहुतमागो अश्वान् देवहूतमानि देवहूतमाने अश्वागो अग्ने अग्ने रथिः रथिरिव दिवेतिव होता होता पूर्यः पूर्यः सदः सद इति सदः षष्ठस्कन्द स्कन्द पृथिवी मनो अनुद्यामिमम् इमम् च योनिमनो अनुयः पूर्वः पूर्व इति पूर्वः योनिम् योनिमनो सञ्चरन्तम् सञ्चरन्तम् द्रप्स सञ्चरन्तमिति सञ्चरन्तम् द्रप्सञ्जुहोमि होम्यनो अनुसप्त होत्राः होत्रा इति होत्राः भूदिदम् इदं विश्वस्य भुवनस्य भुवनस्य वाजिनम् वाजिनमग्नेः अग्नेर्वैश्वानरस्य वैश्वानरस्य च चेति च ज्योतिषा ज्योतिष्मान् रुक्मः रुक्मा वर्चसा वर्चस्वान् वर्चस्वानिति वर्चस्वान् चेत्वा वारुचे चेत्वा समित् स्रवन्ति सरितः सरितो न धेनाः धेना इति धेनाः अन्तर्हृदा मनसा पूयमानाः पूयमाना इति पूयमानाः धारा अभिजाकशीमि जाकशीमीति जाकशीमि हिरण्ययो वेतसः वेतसो मध्ये आसा
आसामित्यासा सुवर्णः सुपर्णो मधुकृत सुवर्ण इति सुवर्णः मधुकृत्कुलाये मधुरिति मधुकृते कुलाये भजन्ने भजन्नास्ते आस्ते मधु मधुदेवताभ्यः देवताभ्य इति देवताभ्यः अस्यासते आसते हरयः हरयः सप्त सप्ततीरे तीरे स्वधा स्वधान्दुहानाः स्वधामिति स्वधा दुहाना अमृतस्य तस्य धारा धारामिति धारा तच्छय्यो न वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तुद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 सुवर्णं घर्मं परिवेदवेनम् इन्द्रस्यात्मानन्दशधाचरन्तम् अन्धः समुद्रे मनसा चलन्तम् ब्रह्माण्डविन्दद्दशहोतारमर्णे अन्तः प्रविष्टः शास्ता जनानाम् एकः सन् बहुधा विचारः शतकं शुक्राणि यत्रैकम् भवन्ति सर्वे वेदा यत्रैकम् भवन्ति सर्वे होतारो यत्रैकम् भवन्ति समानसीन आत्मा जनानाम् अन्तः प्रविष्टः शास्ता जनानागुं सर्वात्मा सर्वा प्रजा यत्रैकम् भवन्ति चतुर्होतारो यत्र सम्पदम् गच्छन्ति देवैः समानसेन आत्मा जनानाम् ब्रह्मेन्द्रमग्निम् जगतः प्रतिष्ठा दिव आत्मानकम् सवितारम् बृहस्पतिम् चतुर्होतारम् प्रदिशो न क्लुप्तम् आचो वीर्यम् तपसान्वविन्दत् अन्तः प्रविष्टम् कर्तारमेतम् त्वष्टारकौ रूपाणि विकुर्वन्तम् विपश्चिम् अमृतस्य प्राणै यज्ञमेतम् चतुर्होतृणामात्मानम् कवयो निचित्युः अन्तः प्रविष्टम् कर्तारमेतम् देवानाम् बन्धुनिहितम् गुहासु अमृतेन क्लुप्तै यज्ञमेतम् चतुर्होतृणामात्मानम् कवयो निचित्युः शतम् नियुतः परिवेद विश्ववारः विश्वमिदम् वृणाति इन्द्रस्यात्मा निहितः पञ्चहोता अमृतम् देवानामायुः प्रजानाम् इन्द्रगौ राजानगौ सवितारमेतम् वायोरात्मानम् कवयो निचित्युः रश्मिगौ रश्मीनाम् मध्ये तपन्तम् ऋतस्य पदे कवयो निपान्ति यहाण्डकोशे भुवनम् बिभर्ति अनिर्भिन्नः सन्नथ लोकान् विदृष्टे यस्याण्डकोशकम् शुष्ममाहुः प्राणमुल्बम् तेन क्लुप्तोऽमृतेनाहमस्मि सुवर्णम् कोशकम् रजसा परिवृतम् देवानाम् वसुधानीम् विराजम् अमृतस्य पूर्णान्तामुकलाम् विदक्षते पादकम् षड्ढोतुर्नगिरा विवित्से येन तवः पञ्चधोतक्लुप्ताः उत वा षड्ढा मनसोतक्लुप्ताः तगुम् षड्ढोतादमृतुभिः कल्पमानम् ऋतस्य पदे कवयो निपान्ति अन्तः प्रविष्टम् कर्तारमेतम् अन्तश्चन्द्रमसि मनसा चरन्तम् सहैव सन्तन्न विचारन्ति देवाः इन्द्रस्यात्मानगुम् शतथा चरन्तम् इन्द्रो राजा जगतो यजीषे सप्तहोता सप्तधा विक्लुप्तः परेण तन्त्रम् परिशिच्यमानम्
अन्तरादित्ये मनसा चलन्तम् देवानाम् हृदयम् ब्रह्मान्वविन्दत् ब्रह्मैतद्ब्रह्मण उज्जभार अर्कज्ञश्चोदन्तगुं शरीरस्य मध्ये आयस्मिन् सप्तभैरवः मेहन्ति बहुलागिश्रियम् पक्वस्वामिन्द्रगोमतीम् अच्युताम् बहुलागिश्रियम् सहरिर्वसुवित्तमः पेरुरिन्द्राय पिन्वते पक्वस्वामिन्द्रगोमतीम् अच्युताम् बहुलागिश्रियम् माह्यमिन्द्रो नियच्छतु शतगुं शतास्य युक्तो हरीणाम् अर्वाणायातु वसुभिरश्मिरिन्द्रः प्रमगुंहमानो बहुलागिश्रियम् रश्मिरिन्द्रः सविता मे नियच्छतु घृतम् तेजो मधुमदिन्द्रियम् मय्ययमग्निर्दधातु हरिः पतङ्गः पटरी सुपर्णः दिवीक्षयो नभसाययेति स न इन्द्रः कामवलम् ददातु पञ्चारम् चक्रम् परिवर्तते पृथु हिरण्यज्योतिः शरीरस्य मध्ये अजस्रम् ज्योतिर्नभसा सर्पदेति स न इन्द्रः कामवलम् ददातु सप्तयुञ्जन्त्यरथमेकचक्रम् एको अश्वो वहति सप्तनामा त्रिणाभिचक्रमजरमनर्वम् येनेमा विश्वा भुवनानि च स्तुः भद्रम् पश्यन्त उवसे दुरग्रे तपो दीक्षामृषयः सुवर्गितः ततः क्षत्रम् वरमोजश्च जातम् तदस्मै देवाभिसन्नमन्तु श्वेतगुम् रश्मिम्भो भुज्यमानम् अवान्नेतारम् भवनस्य गोपाम् इन्द्रनिजिज्ञः परमेद्योमन् रोहिणीः पिङ्गलालेकरूपाः क्षरन्तीः पिङ्गलालेकरूपाः शतगुम् सहस्राणि प्रयुतानि नाव्यानाम् अयश्वेतो रश्मिः परिसर्वमिदम् जगत् प्रजाम् पशून् धनानि अस्माकम् ददातु श्वेतो रश्मिः परिसर्वम् बभूव सुवर्मह्यम् पशून् विश्वरूपान् पतङ्गभक्तमसुरस्य मायया हृदा पश्यन्ति मनसा मनीषिणः समुद्रे अन्तः कवयो विचक्षते मरीचीनाम् पदमिच्छन्ति वेधसः पतङ्गो वाचम् मनसा बिभर्ति ताम् गन्धर्वोपदद्गर्भे अन्तः ताम् द्योतमानागस्वर्यम् मनीषाम् हृदस्य पदे कवयो विभान्ति ये ग्राम्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः अग्निस्तागुमग्रे प्रमोक्तु देवः प्रजापतिः प्रजया संविधानः वीरज्ञः सुरे सुरे इममस्मासु नियच्छतम् प्रप्रयज्ञमरिन्द्रिय ये ग्राम्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः तेषाम् सप्तानाम् विहरन्तिरस्तु प्रायस्पोषाय सुप्रजास्त्वाय सुवीर्याय यारण्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः आयुस्तागमग्रे प्रमोक्तु देवः प्रजापतिः प्रजया संविधानः इडायै सप्तम् घृतवच्चराचरम् देवान्वविन्दन् गुहाहितम् यारण्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः तेषाम् सप्तानामिहरन्तिरस्तु प्रायस्पोषाय सुप्रजास्त्वाय सुवीर्याय तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्
हरिः ॐ